वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरे पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृत आचार्यः अस्मि। अद्य नागेशोपाध्याय विरचितायां लघुमंजूषायां धात्वर्थ निरूपणे सप्तमः अन्तिमश्च पाठ्यांशः अद्य मया अध्याप्यते। अयं पाठ्यांशः मंजूषा ग्रन्थे वस्तुतस्तु एतच्छास्त्रीय इति वाक्यादारभ्य भाष्ये प्रयुक्तमित्यलम् इति वाक्यपर्यन्तं वर्तते इति भवद्भिः मनसि स्थापनीयम्। अस्य पाठस्य मुख्याः अंशाः एते वर्तन्ते। वस्तुतस्तु इत्यादिना नागेशोपाध्यायेन सकर्मकत्वं परिष्कृतं वर्तते। एतच्छास्त्रीय कर्मसंज्ञकार्थान्वय्यर्थकत्वं सकर्मकत्वं तदनन्वय्यर्थकत्वम् अकर्मकत्वम् इति। अतएव अध्यासिता भूमयः इत्यादि सिद्धिः। ननु मासमास्यते देवदत्तेन इत्यादौ आस्यादेः कालादिकर्मणा सकर्मकत्वात् कथं भावे लकारः इति प्रश्नः। तत्र समाधानम् एवं वर्तते। शास्त्रे अकर्मकपदस्थकर्मपदेन कालभावाध्वदेशभिन्नानामेव ग्रहणम् इति। अतः कालादिकर्मणा आस्यादेः न सकर्मकत्वं किन्तु अकर्मकत्वमेव। विक्लित्यनुकूल व्यापारः पचेरर्थः स च अनेकविधः। नश्यतेः अदर्शनानुकूल व्यापारः अर्थः स च ध्वंस सामग्रीरूपः व्यवधानाद्यनुकूल व्यापार रूपश्च। जानातेः विषयतया ज्ञानं फलं तदनुकूलः आत्ममनस्संयोगः व्यापारः। इच्छतेः इच्छानुकूलं ज्ञानम् अर्थः। पतिः गमिवत् सकर्मकः नरकं पतितः इत्यादि प्रयोगात्। विभागजन्य संयोग मात्र परत्वे पतेरकर्मकत्वम्। तन्मात्र परत्वम् इत्यस्य तद्व्यधिकरण व्यापारस्यैव निषेधः न तु समानाधिकरणस्य व्यापारस्य। सर्वस्यापि धातोः फलावच्छिन्न व्यापार बोधकत्वात्। क्रुयः उत्पत्ति व्यधिकरणः तदनुकूल व्यापारः अर्थः। एते विषयाः अस्मिन् पाठ्यभागे प्रधानतया वर्तन्ते इति भवद्भिः ज्ञातव्यम्। अस्य पाठस्य उपोद्घातः संक्षेपेण भवतां सौकर्याय मया उच्यते। एतावत्पर्यन्तं सकर्मकत्वपरिष्काराः अनेक प्रकाराः उक्ताः। तत्र वस्तुतस्तु इत्यादिना यत् सकर्मकत्वम् उक्तं नागेशेन तदिदानीं प्रतिपाद्यते। अयमेव सिद्धान्तः इति भवद्भिः मन्तव्यम्। एतच्छास्त्रीय कर्मसंज्ञकार्थान्वय्यर्थकत्वं सकर्मकत्वम् इति संक्षेपेण विवरणं क्रियते मया। एतच्छास्त्रीया या कर्मसंज्ञा तादृश कर्मसंज्ञकः यः अर्थः
तदन्वयी यः अर्थः तत्कत्वं सकर्मकत्वम् इति। संक्षेपेण पचि धातोः समन्वयः क्रियते। चैत्रः तण्डुलं पचति इति प्रयोगः। तण्डुलम् इत्यत्र कर्तुरीप्सिततमं कर्म इति सूत्रेण तण्डुलस्य कर्मसंज्ञा विहिता। अतः एतच्छास्त्रीया या कर्मसंज्ञा इत्युक्तौ कर्तुरीप्सिततमं कर्म इति सूत्रेण विहिता कर्मसंज्ञा। तादृश कर्मसंज्ञकः यः अर्थः तण्डुलः। यतः तण्डुलस्य कर्मसंज्ञा विहिता, कर्मसंज्ञकः अर्थः तण्डुलः, तदन्वयी अर्थः विक्लित्तिः। तण्डुलः कुत्र अन्वेति? विक्लित्तौ अन्वेति। तादृशविक्लित्त्यर्थकत्वं धातोः पचि धातोः वर्तते इति कृत्वा पचि धातोः सकर्मकत्वं वर्तते। तदनन्वय्यर्थकत्वम् अकर्मकत्वं। संक्षेपेण अत्रापि अर्थः प्रतिपाद्यते मया। घटो अस्ति इति प्रयोगः, घटो भवति इति प्रयोगः। तत्र घटादीनां कर्मसंज्ञा केनापि सूत्रेण न प्रवर्तते। अतः एतच्छास्त्रीय कर्मसंज्ञकार्था अनन्वयी यत् फलम् उत्पत्तिः अथवा सत्ता तदर्थकत्वम् असधातोः वर्तते इति कृत्वा तत्र तदनन्वय्यर्थकत्वरूप अकर्मकत्वं वर्तते। एतादृश अकर्मकत्वं सकर्मकत्वं च आश्रितमिति हेतोः अध्यासिता भूमयः इत्यादि प्रयोगसिद्धिः तस्मिन् पाठ्यांशविवरणे मया इतोपि स्पष्टतया उच्यते। अत्र अयं प्रश्नः उदेति। मासमास्यते देवदत्तेन इत्यत्र मास शब्दात् अथवा मासस्य, मास शब्दात् इति मास्तु, मासस्य अकर्मकधातुभिर्योगे इत्यादि वार्तिकेन कर्मसंज्ञा विहिता। एवञ्च एतच्छास्त्रीय कर्मसंज्ञकार्धान्वय्यर्थकत्वरूप सकर्मकत्वम् आसधातो वर्तते। एवञ्च आस्यादेः कालादिकर्मणा सकर्मकत्वात् कथं भावे लकारः भवति? मासम् आस्यते देवदत्तेन इति प्रश्नः उदेति। अत्र इदं समाधानं शास्त्रे अस्मिन् अकर्मकपदस्थकर्मपदेन कालभावाध्वदेशभिन्नानामेव ग्रहणम्। अतः मासरूपकालकर्मणा सकर्मकत्वं नैव आपादयितुं शक्यते आसधातौ, किन्तु अकर्मकत्वमेव सिद्धं भवति। इदानीं केषाञ्चन धातूनाम् अर्था अपि प्रतिपादिताः मञ्जूषायां। तत्र विक्लित्यनुकूलव्यापारः पचेरर्थः स च अनेकविधः इति इतः प्रागेव प्रतिपादितम्। उत्कारः अधिश्रयणम् अधश्रयणम् इत्येवमादिकम्। एवं नश धातोः अदर्शनानुकूलव्यापारः अर्थः, अदर्शनं फलं तदनुकूलव्यापारः व्यापारः। स च व्यापारः ध्वंस सामग्रीरूपः। एवं स च व्यापारः व्यवधानाद्यनुकूलव्यापाररूपश्च। नाम कदाचित् ध्वंसानुकूलव्यापारः भवेत्, कदाचित् व्यवधानाद्यनुकूलव्यापाररूपोऽपि भवेत्। एवं कथने प्रयोजनं तदंशनिरूपणसन्दर्भे अहं वदामि। एवं ज्ञाधातोः विषयतया ज्ञानं फलं, तदनुकूलः आत्ममनस्संयोगः व्यापारः। एवं इच्छतेः इषधातोः इच्छानुकूलं ज्ञानम् अर्थः। पतिः गमिवतु सकर्मकः, नरकं पतितः इत्यादि प्रयोगात्।
यदि पतधातुः विभागजन्यसंयोगमात्रपरः तदानीं तस्य अकर्मकत्वम्। तन्मात्रपरत्वम् इत्युक्तौ अयि भोः व्यापारार्थकत्वं नास्ति वा इति नैव प्रष्टव्यम्। विभागजन्यसंयोगमात्रपरत्वम् इत्युक्तौ विभागजन्यसंयोगव्यधिकरणव्यापारस्य निषेधः इत्यर्थः, न तु विभागजन्यसंयोगसमानाधिकरणव्यापारस्य निषेधः। कुतः? सर्वस्यापि धातोः फलावच्छिन्न व्यापारबोधकत्वात्। अंततः क्रुञ् धातोः उत्पत्तिव्यधिकरिणः उत्पत्त्यनुकूल व्यापारः अर्थः। इतः प्राक् सकर्मकत्वम् अनेकधा प्रदर्शितं वर्तते। व्यापार व्यधिकरण फलवाचकत्वं सकर्मकत्वमिति। इतः प्राक् प्रतिपादितं वर्तते। इदानीं वस्तुतस्तु इत्यादिना नागेशोपाध्यायैः सिद्धान्तः प्रदर्शितः वर्तते। एतच्छास्त्रीय कर्मसंज्ञकार्धान्वय्यर्थकत्वं सकर्मकत्वम् इति। तदनन्वय्यर्थकत्वम् अकर्मकत्वम् इति। व्याकरणशास्त्र विहिता या कर्मसंज्ञा तद्वान् यो अर्थः तदन्वयी यो अर्थः तद्वत्वम् इति परिष्कारस्य अर्थः। चैत्रस्तण्डुलं पचति इत्यत्र पचधातोः अनेन परिष्कारेण सकर्मकत्वं कथं लभ्यते इति विवरणं क्रियते मया। एतच्छास्त्रीय कर्मसंज्ञा इत्युक्तौ कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्मसंज्ञा तण्डुलस्य विहिता वर्तते। तादृश कर्मसंज्ञाकः यः अर्थः इत्युक्तौ तण्डुलः। तदन्वयी यो अर्थः इत्युक्तौ विक्लित्तिः। तदर्थकत्वेन नाम तादृश विक्लित्तिरूप फलवाचकत्वेन पचेः सकर्मकत्वं सिद्धं भवति। एवं चैत्रो ग्रामं गच्छति इत्यत्र अनेन परिष्कारेण गम्लुधातोः सकर्मकत्वं सिद्धं भवति। एतच्छास्त्रीय कर्मसंज्ञा इत्युक्तौ तत्रापि कर्तुरीप्सिततमं कर्म इति सूत्रेण ग्रामस्य कर्मसंज्ञा विहिता। अतः एतच्छास्त्रीय कर्मसंज्ञाकः यः अर्थः ग्रामः। तदन्वयी यो अर्थः इत्युक्तौ उत्तरदेशसंयोगः फलम्। तद्वाचकत्वेन गम्लुधातोः सकर्मकत्वं सिद्धं भवति। एवं अन्यत्रापि हरिं भजति इत्यादावपि तत्तद्धातूनां सकर्मकत्वं सिद्धं भवति। घटोऽस्ति घटो भवति इत्यादौ तु अस्त्यादेः एतादृशं सकर्मकत्वं नास्ति, किन्तु तदनन्वय्यर्थकत्वरूपम् अकर्मकत्वमेव तत्र वर्तते। तत्र घटोऽस्ति घटो भवति इत्यादौ घटादेः कर्मसंज्ञा केनापि सूत्रेण न विहिता। अतः एतच्छास्त्रीय कर्मसंज्ञकार्थ अनन्वय्यर्थकत्वं धातोः वर्तते। नाम एतच्छास्त्रीय कर्मसंज्ञाकः अथवा कर्मसंज्ञकः यः अर्थः तदनन्वयी अर्धवाचकत्वमेव धातौ अस्ति। तदनन्वयी यो अर्थः इत्युक्तौ उत्पत्तिः सत्ता इत्यादि तद्वाचकत्वेन अस्त्यादेः अकर्मकत्वं सिद्धं भवति। एतच्छास्त्रीय कर्मसंज्ञकार्धान्वय्यर्थकत्वमेव सकर्मकत्वमिति वक्तव्यम्।
न तु व्यापारविधिकरणफलवाचकत्वं सकर्मकत्वम्। कुतः इत्युक्तौ तथा तस्मिन् पक्षे एकः दोषः अस्ति। पश्यन्तु, अध्यासिता भूमयः इति प्रयोगः। अत्र भूमिपदार्थस्य अधिकरणसंज्ञा नाम आधाररूपत्वम् अस्ति। तत्र आधाररूपस्य भूमिपदार्थस्य अधिशींस्थासां कर्म इति सूत्रेण कर्मसंज्ञा विहिता। अतः अधिपूर्वक आसधातोः सकर्मकत्वं सिद्धं भवति। अतः गत्यर्थाकर्मके इत्यादि सूत्रेण आसधातोः भूते कर्मणि क्तप्रत्ययः सिद्धः। अध्यासिता भूमयः इत्यादि प्रयोगः। यदि व्यापारविधिकरणफलवाचकत्वं सकर्मकत्वम् इति उच्यते, अस्मिन् परिष्कारे अध्यासिता भूमयः इत्यत्र सकर्मकत्वं नैव स्यात्। यतः धातोः आसधातोः केवल क्रियावाचकत्वं फलवाचकत्वमेव नास्ति। अतः व्यापारव्यधिकरणफलवाचकत्वाभावात् सकर्मकत्वाभावात् कर्मणि क्तप्रत्ययः न सिद्ध्येत्, भावे एव स्यात्। अतः एतच्छास्त्रीय कर्मसंज्ञकार्धान्वय्यर्थकत्वमेव सकर्मकत्वमिति वक्तव्यम्। तदानीम् अध्यासिता भूमयः इत्यत्र एवं लक्षणसमन्वयः भवति। एतच्छास्त्रीया या कर्मसंज्ञा इत्युक्तौ अधिशींस्थासां कर्म इति सूत्रेण विहिता कर्मसंज्ञा। कर्मसंज्ञकः अर्थः भूमिः। तदन्वयी यः अर्थः इत्युक्तौ सत्ता। तद्वाचकत्वेन अधिपूर्वक आसधातोः सकर्मकत्वं सिद्धं भवति। इदानीम् एतच्छास्त्रीय कर्मसंज्ञकार्थान्वय्यर्थकत्वं सकर्मकत्वमिति सकर्मकलक्षणे एव तात्पर्यम् इति भवद्भिः मन्तव्यम्। अकर्मकलक्षणं तु अर्धाल्लब्धम् इत्यपि भवद्भिः ज्ञातव्यम्। इदानीम् अस्मिन् पक्षे नाम एतच्छास्त्रीय कर्मसंज्ञकार्थान्वय्यर्थकत्वं सकर्मकत्वम् इति अस्मिन् पक्षे मासमास्यते देवदत्तेन इत्यत्र कश्चन दोषः प्रदर्श्यते। पश्यन्तु, अत्र आसधातोः भावे लकारः इष्टः आस्यते इति। परन्तु अत्र मासस्य मासमास्यते देवदत्तेन इत्यत्र मासस्य अकर्मकधातुभिर्योगे देशः कालो भावो गन्तव्योऽध्वा च कर्मसंज्ञक इति वाच्यम् इति वार्तिकेन मासस्य कर्मसंज्ञा विहिता। तत् प्रथमतः भवद्भिः मनसि स्थापनीयम्। इदानीं पश्यन्तु, एतच्छास्त्रीया या कर्मसंज्ञा इत्युक्तौ अकर्मकधातुभिर्योगे इत्यादि वार्तिकेन विहिता कर्मसंज्ञा। तादृश कर्मसंज्ञकः यः अर्थः मासः, तदन्वयी यो अर्थः सत्तारूप व्यापारः, तदर्थकत्वात् आसधातोः सकर्मकत्वम् आगतम्। सकर्मकत्वे भावे लकारः कथं भवति इति अयं प्रश्नः। अकर्मकत्वम् अन्यादृशं शास्त्रे दृश्यते धातोरर्धान्तरे वृत्तेः धात्वर्थेनोपसंग्रहात् प्रसिद्धेरविवक्षातः कर्मणो अकर्मिका क्रिया इति। तत्र यादृशम् अकर्मकत्वं वार्तिके कारिकायां प्रदर्शितं
तादृशम् एकमपि अकर्मकत्वम् आसधातोः सिद्धं न भवति। एवञ्च एतच्छास्त्रीय कर्मसौज्ञकार्थान्वयि अर्थकत्वं सकर्मकत्वम् इति परिष्कारे मासमास्यते देवदत्तेन इत्यत्र आसधातोः सकर्मकत्वात् भावे लकारः कथं वा सिद्ध्येत् इति प्रश्नः। अत्रेदं समाधानम्। अस्मिन् व्याकरणशास्त्रे अकर्मकपदस्थ कर्मपदेन कालभावाध्वदेशभिन्नानामेव ग्रहणम् इति। सामान्यतः अकर्मकपदश्रवणे कर्मरहिताः इति किल अर्थः भासते। कीदृश कर्माणि ग्राह्याणि इत्युक्तौ कालभाव अध्व देश भिन्नान्येव ग्राह्याणि इति। इदानीं भवद्भिः किमुच्यते? मासमास्यते देवदत्तेन इत्यत्र मासरूपकर्मणः सद्भावात् कथम् अकर्मकत्वम् इति। परन्तु अयं कालः अकर्मकपदस्थकर्मपदेन कालभाव अध्व देश भिन्नानामेव ग्रहणात् अत्र कालरूपत्वात् कालभावाध्वदेशभिन्नानाम् अथवा कालभावाध्वदेशभिन्नस्य कस्यापि कर्मणः मासमास्यते देवदत्तेन इत्यत्र अभावात् धातोः अकर्मकत्वं सिद्धं भवति। अतः मासमास्यते देवदत्तेन इत्यत्र आस्यादेः अकर्मकत्वेन भावे लकारः सिद्ध्यति, न कोऽपि दोषः। इदानीं केषाञ्चन धातूनाम् अर्थः विव्रियते मंजूषायां। तत्र पच धातोः अर्थः विक्लित्यनुकूल व्यापारः अर्थः। स च व्यापारः अनेकविधः विक्लित्यनुकूल फूत्कार रूपेण इति। इतः प्रागपि इदं निरूपितं मया। विक्लित्यनुकूलः फूत्कारः, विक्लित्यनुकूलम् अधिश्रयणं, विक्लित्यनुकूलम् अधश्रयणम् इत्यादि रीत्या। एवञ्च स च व्यापारः अनेकविधः, सोऽपि व्यापारः फूत्कारः फूत्कारत्वादिरूपेण भासते इत्यपि तः प्राक् प्रतिपादितं। नानार्थत्वम् अस्माकम् इष्टमेव इत्यपि तत्र प्रतिपादितम्। एकं वारं स्मर्तव्यं भवद्भिः। तत्र फलवाचकत्वेन व्यापारवाचकत्वेन धातोः नानार्थत्वम् अनेकार्थत्वं प्राप्तमेव। इदानीं फूत्कारादिः फूत्कारत्वेन फूत्कारत्वादिरूपेण भासते इत्युक्तत्वात् नानार्थत्वं नागतम् इत्यपि तदा यदुक्तं मया तत् पुनः एकं वारं भवद्भिः स्मर्तव्यम्। अतः तेजसंयोगानुकूल व्यापारमात्रं पत्यर्थः इति नैयायिकोक्तं नादरणीयम् इत्यपि भवद्भिः ज्ञातव्यम्। नेक्स्ट, इदानीं नश धातोः अर्थः विव्रियते। अदर्शनानुकूल व्यापारः नश धातोः अर्थः। पश्यन्तु, घटो नश्यति इति यदि उच्यते तर्हि किं भवति? घटे अदर्शनं जायते, तस्मिन् यददर्शनं तदनुकूल व्यापारः नश्यतेरर्थः। ध्वंसानुकूल व्यापारः इति नोक्तं, तत्तु मनसि भवद्भिः स्थापनीयम्। स च व्यापारः कीदृशः भवति इत्युक्तौ प्रतियोगित्वविशिष्ट ध्वंससामग्रीरूपः भवेत्, व्यवधानाद्यनुकूल व्यापाररूपोऽपि भवेत्। ध्वंसं प्रति प्रतियोगिनः कारणत्वात् प्रतियोगित्वविशिष्ट ध्वंससामग्री व्यापारः इति ग्रन्थोक्तं भवद्भिः ज्ञातव्यम्। इदानीं घटो नश्यति इत्युदाहरणम्। ध्वंसं प्रति प्रतियोगिनः कारणत्वमिति मया उक्तं किल। अतः प्रतियोगित्वविशिष्ट ध्वंससामग्रीरूप व्यापाराश्रयः
घटः, घटनिष्ठम् अदर्शनं फलम्। अत्र धातोः अकर्मकत्वात् फलं व्यापारः उभयमपि एकस्मिन्नेव घटे वर्तते इति भवद्भिः ज्ञातव्यम्। अत्र अदर्शनानुकूलव्यापारः नश्यतेरर्थः इत्युक्तं ग्रन्थे, ध्वंसानुकूलव्यापारः इति नोक्तं। तत्र इदं कारणं, यत्र ध्वंसः नास्ति, व्यवधानमात्रम् अस्ति, व्यवधानमात्रेण अदर्शनमात्रमस्ति, व्यवधानमात्रेण अदर्शनमात्रमस्ति, ध्वंसस्तु नास्ति। इदानीम् अदर्शनानुकूलव्यापारः इत्युक्तत्वात् व्यवधानाद्यनुकूलव्यापारोऽपि ग्रहीतुं शक्यते। तत्र कुतः नश्यतेः अदर्शनानुकूलव्यापारः अर्थः इति वक्तव्यम् इति चेत्, तत्र एकं प्रमाणं प्रदर्श्यते ग्रन्थे। निष्ठासंज्ञासूत्रे भाष्ये उत्पतिते काके नष्टं तद्गृहं भवति इति प्रयोगः। तत्र यदि काकः उत्पतितः स्यात् गृहस्य नाशो भवति वा? अतः तत्र नष्टं गृहम् इत्यस्य अज्ञातं गृहं, बुद्ध्यनारूढं गृहम् इत्येव अर्थः। यदि ध्वंसानुकूलव्यापारः धातोरर्थः इत्युच्यते तर्हि ध्वंसः तत्र नास्ति, सः प्रयोगः नोपपद्येत। अतः अदर्शनानुकूलव्यापारः इत्युक्तत्वात् व्यवधानाद्यनुकूलव्यापारोऽपि ग्रहीतुं शक्यते इति कृत्वा गृहस्य ध्वंसानुकूलव्यापाराश्रयत्वाभावेपि व्यवधानाद्यनुकूलव्यापाराश्रयत्वात् उत्पतिते काके नष्टं तद्गृहं भवति इति प्रयोगः सङ्गच्छते। तत्र नष्टमित्यस्य बुद्ध्यनारूढमित्यर्थः। यतः काकस्य उत्पतितत्वात् इदानीं गृहम् अज्ञातं जातम्, अतः बुद्ध्यनारूढं नाम अज्ञातमित्यर्थः। तत्र हृतं नष्टं च लभ्यते इति एकः स्मार्थप्रयोगः। एतावत्पर्यन्तं ध्वंसानुकूलव्यापारः न नशेरर्थः, किन्तु अदर्शनानुकूलव्यापार एव नशेरर्थः इति प्रतिपादितम्। अतएव कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणादेव हृतं नष्टं च लभ्यते इति स्मार्थप्रयोगः। बाहुसहस्रवान् कार्तवीर्यार्जुनः राजा अस्ति, तस्य स्मरणं यदि क्रियते तर्हि हृतमपि लभ्यते नष्टमपि लभ्यते इति तस्य श्लोकस्य अर्थः। अयि भोः, नष्टं लभ्यते इत्यस्ति। नष्टमित्युक्तौ यदि धातोः नशधातोः ध्वंसानुकूलव्यापारः अर्थः, यदि ध्वंसानुकूलव्यापाराश्रयः यदि भवेत् तर्हि तत् अथवा सः पदार्थः कथं लभ्यः भवति? ध्वंसो जातः इत्युक्तौ यस्य ध्वंसः जातः तस्य पुनर्लाभः कथम्? अतः ध्वंसानुकूलव्यापाराश्रयस्य द्रव्यस्य लाभः सर्वथा असम्भवः। व्यवधानाद्यनुकूलव्यापारः यदि धातोरर्थः तर्हि तादृशव्यापाराश्रयत्वे पुनर्लाभः सम्भवति। यतः व्यवधानेन नष्टमिति व्यवहारः, यदि व्यवधानम् अपह्रियते तर्हि लाभः सुलभो भवति। तत्र व्यापारे कालान्वयः भवति। तत्र एतेन नाशस्य नित्यत्वात् सर्वदा नश्यति इत्यापत्तिरिति निरस्तम्। इदानीं जानात्यर्थः ज्ञाधातोरर्थः
प्रतिपाद्यते। तत्र विषयतासम्बन्धेन ज्ञानं फलं तदनुकूलः आत्ममनस्संयोगः व्यापारः। घटं जानाति इति प्रयोगः स्वीक्रियताम्। तत्र घटस्य कर्मत्वं चैत्रो घटं जानाति इत्यत्र चैत्रस्य कर्तृत्वं घटस्य कर्मत्वं धातोः सकर्मकत्वम् इति भवद्भिः मन्तव्यं। तत्र ज्ञानं फलं घटे वर्तते विषयतासम्बन्धेन। यतः ज्ञानविषयः घटः इति कृत्वा विषयतासम्बन्धेन ज्ञानं घटे वर्तते। तादृशज्ञानानुकूलः व्यापारः इत्युक्तौ आत्ममनस्संयोगः व्यापारः। आत्ममनस्संयोगः इत्यस्य कोऽर्थः इति अनन्तरमेव विव्रियते। स च आत्ममनस्संयोगः समवायसम्बन्धेन चैत्रे वर्तते। अतः चैत्रः कर्ता, घटः कर्म। पुनरेकवारं वदामि, ज्ञानं फलं विषयतासम्बन्धेन घटे वर्तते। येन सम्बन्धेन फलं वर्तते सः सम्बन्धः फलतावच्छेदकसम्बन्धः इति व्यवह्रियते। अत्र विषयतासम्बन्धेन फलं वर्तते इत्युक्तत्वात् फलतावच्छेदकसम्बन्धः विषयतः। एवं येन सम्बन्धेन व्यापारः वर्तते सः सम्बन्धः व्यापारतावच्छेदकसम्बन्धः। अत्र समवायसम्बन्धेन आत्ममनस्संयोगः व्यापारः चैत्रे वर्तते इत्युक्तत्वात् व्यापारतावच्छेदकसम्बन्धः समवायसम्बन्धः। एवञ्च सम्बन्धभेदेन फलव्यापारयोः वैयधिकरण्यात् जानातेः सकर्मकत्वं सिद्धं भवति। मनो जानाति इति प्रयोगः। अत्र मया चैत्रो घटं जानाति इत्युक्तं ग्रन्थे मनो जानाति इति प्रयोगः उक्तः। तत्र कथं समन्वयः इति पश्यन्तु। आत्ममनस्संयोगः व्यापारः इत्यत्र आत्मा इत्यस्य अन्तःकरणमर्थः। मनः पदेन तद्वृत्तिः स्वीकर्तव्या, अंतःकरणवृत्तिः स्वीकर्तव्या। तत्र अंतःकरणस्य सावयवत्वं मनसोपि सावयवत्वम्। अतः अनयोः अवच्छेदकस्य अंशस्य संभवः। सावयवपदार्थेष्वेव अवच्छेदकांश संभवः। अतः अनयोः अंतःकरण वृत्त्योः संयोगः संभवति। पश्यन्तु, कुत्र संयोगः भवति इत्युक्तौ यत्र सावयवकत्वम् अवच्छेदकांश संभवः तत्रैव संयोगः भवति। वृक्षः कपिसंयोगी इत्युदाहरणं स्वीक्रियताम्। वृक्षे कपौ च संयोगः वर्तते। वृक्षोपि सावयवपदार्थः, तत्र अवच्छेदकांशः अस्ति। एवं कपिरपि सावयवपदार्थः, तत्रापि अवच्छेदकांशः अस्ति। एवञ्च अनयोः अवच्छेदकांशसम्भवेन सावयवत्वात् संयोगः सम्बन्धः वृक्षः कपिसंयोगी इत्युच्यते। एवमेव प्रकृते आत्मशब्दवाच्यस्य अन्तःकरणस्य एवं मनःशब्दवाच्यायाः वृत्तेश्च संयोगः घटते एव। तादृश आत्ममनस्संयोग एव व्यापारः। स च व्यापारः समवायसम्बन्धेन मनसि वर्तते। कुतः? गुणगुणिनोः समवायात् संयोगः गुणः। गुणि इत्युक्तौ मनः भवति। गुणि मनः भवति। अतः मनसि एतादृश आत्मनसंयोगः समवायेन वर्तते। एवञ्च फलं ज्ञानं विषयतासम्बन्धेन घटे, व्यापारः आत्मनसंयोगः समवायसम्बन्धेन मनसि। अतः वैयधिकफलव्यापारयोः वैयधिकरण्यात् जानातेः सकर्मकत्वं सिद्धं वर्तते।
नेक्स्ट इदानीम् इषधातोः अर्थः वर्ण्यते। इषधातोः इच्छानुकूलं ज्ञानम् अर्थः। चैत्रः घटम् इच्छति इत्यत्र अयम् इच्छतिः सकर्मकः। तत्र घटस्य कर्मत्वं चैत्रस्य कर्तृत्वं व्यापाराश्रयत्वं। तत्र इच्छा विषयतासम्बन्धेन कुत्र वर्तते? घटे वर्तते। इच्छानुकूलं ज्ञानं समवायसम्बन्धेन कुत्र वर्तते? चैत्रे वर्तते। अतः सम्बन्धभेदेन इच्छारूपफलस्य तदनुकूल ज्ञानरूपव्यापारस्य च वैयधिकरण्यात् अस्य धातोः इच्छतेः सकर्मकत्वं सिद्धं भवति। अयि भोः, घटम् ऐच्छतु इति प्रयोगः। तत्र भूतकाले प्रयोगः, अथवा घटम् एषिष्यति इति भविष्यत्काले प्रयोगः। कुत्रचित् अतीतः, कुत्रचित् अनागतः। घटम् ऐच्छतु इत्यत्र अतीतः। अतीतस्य कथम् इच्छारूपफलाश्रयत्वं भवति? एवं घटम् एषिष्यति इत्यत्र अनागतः घटः। अनागतस्य भविष्यत्कालिकस्य घटस्य कथम् इच्छारूप फलशालित्वं सिद्धं भवति? भविष्यत्कालिकस्य घटस्य इति मास्तु, तत्र एषिष्यति इति प्रयोगात् अनन्तरम् इच्छति अयम्। भविष्यत्कालीना इच्छा भविष्यत्कालिक इच्छाश्रयत्वं कथं सिद्धं भवति? अथवा एवमपि वक्तुं शक्यते। तत्र किमुक्तं ग्रन्थे? अतीत अनागतयोरपि, अतीतस्य अनागतस्य च फलशालित्वम् इच्छाश्रयत्वं कथं? बुद्ध्युपारोहात्। बुद्धौ अतीतोपि सिद्धः, अनागतोपि सिद्धः। अतः बुद्ध्युपारोहम् अथवा बुद्धिम् उपारूढयोः अतीतानागतयोः इच्छाश्रयत्वं सिद्धं भवति। इदानीं पतधातोः अर्थः विव्रियते। पतिः गमिवत् सकर्मकः। यथा गम्लुधातुः सकर्मकः, एवं पतधातुरपि सकर्मकः। कुतः? नरकं पतितः इत्यादि प्रयोगात्। तत्र नरकं पतितः इति यदि पतधातुः अकर्मक एव भवेत् चेत् नरकमिति तत्र कथं द्वितीया विभक्तिः? कर्मसंज्ञा सत्वे एव किल द्वितीया विभक्तिः। अतः कर्मसंज्ञया भाव्यं, कर्मत्वेन भाव्यम् इत्युक्तौ धातोः सकर्मकत्वमपि आवश्यकम्। नाम पतधातौ अथवा पतधातोः विभागजन्यसंयोगः फलम् अर्थः उच्यते किल। तादृश विभागजन्य संयोगानुकूल व्यापारः यदि धात्वर्थः भवति चेत् तर्हि धातोः सकर्मकत्वं तत्रापि विभागजन्य संयोगानुकूल व्यापारः तादृश संयोग व्यधिकरणः यदि भवति तर्हि धातोः सकर्मकत्वं वृक्षात् पर्णं
भूमिं स्पृशति इति प्रयोगः। वृक्षात् पर्णं भूमिं पतति इत्यपि। वृक्षात् पर्णं भूमिं पतति। तत्र कर्मणः सद्भावात् धातोः सकर्मकत्वं नरकं पतितः। कर्मणः सद्भावात् सकर्मकत्वं नाम फलं नरकं पतितः इत्येव स्वीक्रियताम्। तत्र फलाश्रयत्वेन विभागजन्यसंयोगरूप फलाश्रयत्वेन तत्र नरकस्य कर्मसंज्ञा इति भवद्भिः वक्तव्यं। तद्व्यधिकरण व्यापाराश्रयत्वेन पतितः इति तस्य पुरुषस्य कर्तृसंज्ञा भवद्भिः वक्तव्यम्। यदि विभागजन्य संयोग एव अर्थः, तत्र किमुक्तं विभागजन्य संयोगमात्रस्य धात्वर्थत्वे इत्युक्तम्। अनेन ग्रन्थेन किं ज्ञायते, व्यापार एव नार्थः धातोः इति ज्ञायते किल इति चेत् अत्र इदं समाधानं विभागजन्य संयोगमात्रस्य धात्वर्थत्वे इत्यस्य मात्रपदेन तद्व्यधिकरण व्यापारस्य एव निषेधः इति भवद्भिः ज्ञातव्यम्। समानाधिकरण व्यापारस्य निषेधे तु तात्पर्यं नास्ति। एवञ्च विभागजन्य संयोग मात्रस्य धात्वर्थत्वे नाम विभागजन्य संयोग रूप फलस्य तत्समानाधिकरण व्यापारस्यापि धात्वर्थत्वे किं भवति, धातोः अकर्मकत्वं भवति। यदि विभागजन्य संयोग व्यधिकरण व्यापारः धात्वर्थः चेत् पतधात्वर्थः चेत् तदानीं धातोः सकर्मकत्वमेव भवति इति भवद्भिः ज्ञातव्यम्। एतत् फललक्षणनिरूपणावसरे मया स्पष्टीकृतं वर्तते। अन्ततः क्रूयि धातोः अर्थः कः इति द्रष्टव्यम्। उत्पत्त्यनुकूल व्यापारः क्रूयि धातोः अर्थः। चैत्रः घटं करोति इत्यत्र उत्पत्तिः फलं घटे वर्तते, तदनुकूल व्यापारः चैत्रे वर्तते। अतः धातोः सकर्मकत्वम् अस्ति। उत्पत्तिरूप फलाश्रयत्वेन घटस्य कर्मत्वं तदनुकूल व्यापाराश्रयत्वेन चैत्रस्य कर्तृत्वं च सिद्धं भवति। परन्तु यत्नमात्रार्थकत्वं तु क्रूयः नैव वक्तव्यं। तथा सति यति धातुः यथा अकर्मकः भवति तथा क्रूयि धातुरपि अकर्मको भवेत्। अतः उत्पत्त्यनुकूल व्यापारः क्रूयि धातोः अर्थः इति अवश्यं स्वीकर्तव्यं। तदानीं फलव्यापारयोः भिन्नाधिकरण वृत्तित्वात् धातोः सकर्मकत्वं सिद्धं भवति। एवं रीत्या केषाञ्चन धातूनाम् अर्थनिरूपणमपि कृतम् अस्मिन् धात्वर्थनिरूपणे। एवं रीत्या मंजूषायां धात्वर्थनिरूपणं समाप्तम् इति मया उच्यते।